देवीं वाजमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमूर्जन्दुहारा धेनुर्वागस्मानुपतुश्रुतैतो भागते येनैवैनं प्रणयति ब्राह्मण आर्षेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति ॐ रुद्रास्महग्नैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु पवित्रीकरणम् ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः आचमनम् ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः करौ प्रक्षाल्या पवित्रं हृत्वा ॐ पवित्रवन्तः परिवाजमासते पितैषाम् पुत्रमभिरक्षते व्रतम् महः समुद्रो अरुणस्थिरो दधे धीरा इत्ये कृद्गरुणे श्वारभम् पवित्रं धृत्वा प्राणायामः प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः ॐ आपूज्य वेदसमृतं ब्रह्मभूर्भुवस्वभो गणेशादिदेवता नमस्कारः ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्गजायेषु विघ्नस्वस्य न जायते शुक्लाम्बरधरं विशिषं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नहरिणे तस्मै गणाधिपतये नमः सर्वेषु कार्येषु समस्तदेशेष्वशेषकार्येषु तथेश्वरेश्वरः सर्वस्वरूपे भगवाननादिर्ममास्तु माङ्गल्याभिवृद्धये हरिः यत्र योगेश्वरः कृष्णो यत्र पार्थोरनुद्धः तत्र श्रीर्ययो भूतिर्ध्रुवानेतिर्मतिर्मम अनन्या चिन्तयन्तो माये जनाः पर्युपाशते एषा
यामि युक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाम् अमङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनो हरिः मङ्गलम् भगवान् विष्णो मङ्गलम् मनसोदरः मङ्गलम् पुण्डरीकाक्षो मङ्गलम् गरुडध्वजः सर्वमङ्गलमातारो पार्वती परमेश्वरौ गणेशस्कन्दसंयुक्तो वन्दे वाञ्छितसिद्धये यशिवो नामरूपायभ्याञ्जा देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम् तदेव लग्नम् सुदिनम् तदेव तारावलम् चन्द्रबलम् तदेव विद्यावलम् दैववलम् तदेव लक्ष्मीबले देवियुगम् स्मरामि श्रीलक्ष्मीनारायणाभ्याम् नमः वाणी हिरण्यगर्भाभ्याम् नमः उमामहेश्वराभ्याम् नमः सीतारामाभ्याम् नमः शचीपुरन्दराभ्याम् नमः अरुन्धदेवनिष्ठाभ्याम् नमः दुर्गायै नमः गणपतये नमः क्षेत्रपालाय नमः वास्तुपुरुषाय नमः मातृभ्यो नमः पितृभ्यो नमः गुरुभ्यो नमः आचार्येभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवताभ्यो नमः ॐ यावती वै देवतास्ताः सर्वा वेदविधिब्राह्मणेव सन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्ना श्रीलङ्कीर्तये देता एव देवताः प्रीणाति सर्वेभ्यो ब्राह्मणेभ्यो नमः प्रारम्भकालः सुमुहूर्तोऽस्ति भवन्तो ब्रुवन्तो प्रारम्भकालः सुमुहूर्तमस्तु हस्ते पुष्पाक्षतान् गृहीत्वा सङ्कल्पम् कुर्यात् ॐ स्वस्ति शुभाभ्याम् शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीये परार्धे श्रीहरे श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे कलियुगे कलिप्रथमपादे द्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे महर्षिज्ञानयुगीयवैदिकविश्वप्रशासनस्य राजधान्याम् पूर्णभूमौ भारतवर्षस्य ब्रह्मस्थाने महर्षिवेदविज्ञानविश्वविद्यापीठपरिसरे प्रभवादिषष्टिसंवत्सराणाम् मध्ये प्लवनामसंवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे अद्य अक्षय्यतृतीयाम् शुभतिथौ बृहस्पतिवासरयुक्तायाम्
मृगशिरादिवसनक्षत्रे शुभयोगशुभकरणे एवं ग्रहगणगुणविशेषेण विशिष्टायां पुण्यायां महापुण्यशुभतिथौ मेषराशिस्थिते श्रीसूर्ये वृषभराशिस्थिते श्रीचन्द्रे कर्कराशिस्थिते श्रीभौमे वृषभराशिस्थिते श्रीबुधे मकरराशिस्थिते श्रीदेवगुरौ मेषराशिस्थिते श्रीशुक्रे सिंहराशिस्थिते श्रीशनौ मकरराशिस्थिते श्रीराहौ कर्कराशिस्थिते श्रीकेतौ अद्य अक्षय्यतृतीयां शुभतिथौ अमुकगोत्रोत्पन्नः अमुकनामशर्माहम् ब्रह्मलीनमहर्षिमहेशयोगिवर्यैः सङ्कल्पित महर्षिवैदिकविश्वप्रशासनम् विजयन्ते तराम् महर्षिरामराज्यप्रशासनम् विजयन्ते तराम् महर्षिवैदिकविश्वप्रशासनम् विजयन्ते तराम् इति सङ्कल्पसिद्ध्यर्थम् अद्य अक्षय्यतृतीयां शुभतिथौ नानानामगोत्रोत्पन्नैः ब्राह्मणैः सह श्रीमहाविष्णोः पूजनं कर्तुम् आदौ महागणपतिपूजापुरःसरम् आसनादिविधिपूर्वकम् श्रीमहाविष्णोः षोडशोपचारपूजनं करिष्ये ॐ यज्जाग्रतो दूरमुदैति सर्वं तत्सुप्तस्य तथैवैति दूरं जवं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु सङ्कल्पितकर्मणि सुसिद्धिर्भवतु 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 आदौ महागणपतिपूजनम् ध्यानम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् ददं च वरदं हस्तैर्विभ्राणं मोषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाशसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यालो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ विघ्नहर्ता महागणपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहनम् ॐ आतो न इन्द्रक्षुमन्दं चित्रं ग्रामं सङ्ग्रहाय महासेन लक्षिणेना नमो
यस्यापो नामो नामो विरूपेभ्यः ॐ गणानन्त्रा गणपते गङ्गवामहे कविमवश्रवस्तमम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन् ज्योतिभिः सीदसादनम् ॐ इमाय ब्रह्मणस्पते विशोतेर्वाकीराते सद्रेजे स्वः महागणपतये नमः आवाहयामि आवाहित श्रीमहागणपतये नमः रत्नसिंहासनार्थे अक्षतान् समर्पय महागणपतये नमः पाद्यं समर्पयामि महागणपतये नमः अर्घ्यं समर्पयामि महागणपतये नमः आचमनीयं समर्पयामि स्नानमहं कारयिष्ये ॐ आपोहिष्टामयो भुवस्तानभूषे दधातन महेरणाय गच्छते यो वः शिवतमोरथस्तस्य भाजय देहनः कुलतेरिव मातरः स्मारङ्गमामभूयस्य क्षयाय जिन्वत आभोजनयसारः महागणपतये नमः स्नानम् समर्पयामि स्नानान्ते आगमनीयम् समर्पयामि वस्त्रम् युवम् वस्त्राणि ते वसा वसाते युवो रक्षिद्रामन्तमोहसर्गाः हवातिरतमदृतानि विश्वरुतेन मित्रा वरुणा सचेते महागणपतये नमः वस्त्रोपवस्त्रे समर्पयामि उपवीतम् यज्ञोपवीतम् परमम् पवित्रम् प्रजापतेरम् सहजम् पुरस्तात् आयुष्यमग्रम् व्रजमञ्च शुभ्रम् यज्ञोपवीतम् परमस्तु तेजः महागणपतये नमः उपवीतम् समर्पयामि वस्त्र उपवस्त्र उपवीतान्ते आचमनीयम् समर्पयामि चन्दनम् ॐ गन्धद्वारान्दुरादर्शाम् नित्यमुष्टाङ्गरेषिणी ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियम् महागणपतये नमः दिव्यश्रीपरिमलगन्धान् धारयामि गन्धस्योपरि हरिद्रा कुङ्कुमम् समर्पयामि ॐ अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्दपुत्रका उत पुरन्न धृष्णवर्चत अक्षतान् समर्पयामि पुष्पाणि ॐ आयने ते परायणे दूर्वारोहन्तु पुष्पिणी प्रदांश्च पुण्डरीकानि समुद्रस्य गृहाति मे पुष्पाणि समर्पयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूम्रकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ भारचन्द्राय नमः
ॐ गजाननाय नमः द्वादशनामपूजान् समर्पयामि रूपः दर्शयामि ॐ उद्दीप्य स्वजातवेदो भग्नं निररतिं मम पशोर्गुश्च मह्यमावहरीवरं च दिशो दिश मारोहि गुंसेज्जातवेदो रामश्वं पुरुषं जगत् अभिव्रतग्नागहि श्रिया मा परिपादय प्रत्यक्षदीपं दर्शयामि धूपदीपान्ते आचमनीयं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्तुवः अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मै पुण्डरीकाक्षं सलाह्याभ्यन्तरश्रुतिः ॐ सत्यं तर्तेन परिषिञ्चामि अमृतात्मने अमृतोपस्तरणमधि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ मृदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा सपरिवार श्रीविघ्नहर्ता महागणपतये नमः पुरतस्थापित शुष्कपल शर्कराखण्डमहानैवेद्यं निवेदयामि अमृतापिधानमसि स्वाहा हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि गण्डूषं समर्पयामि करोद्वर्तनार्थे चन्दनं समर्पयामि ताम्बूलं पूगीफलसमायुक्तं नागवल्लीदलैर्युतं चूर्णं कर्पूरसंयुक्तं ताम्बूलं प्रतिगृह्यताम् मुखशुद्ध्यर्थे ताम्बूलं समर्पयामि हिरण्यगर्भसमवर्तताग्रे भूतस्य जातः प्रतिरेकः आसीत् सदा धारपृथिवीन्याहुतेनां तस्मै देवाय हविषामिदे सुवर्णपुष्पदक्षिणां समर्पयामि मङ्गलनीराजनं च करिष्ये ॐ नमो व्रातपदये नमो गणपदये नमः प्रमथपदये नमस्ते अतुलम्बोदरायै गदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमो कर्पूरनीराजनं समर्पयामि नीराजनान्ते आचमनीयं समर्पयामि पुष्पाक्षतान् समर्पयामि रक्षान् धारयामि करौ प्रक्षाल्य मन्त्रपुष्पाञ्जलि ॐ निशुशिशुवीरगणपते गणेशत्वाहुर्विप्रतमङ्गलीनां नरते त्वत्क्रियते किञ्चदारे महामर्कं मघवं चित्रमर्क्या महागणपतये नमः मन्त्रपुष्पाञ्जलिं समर्पयामि प्रार्थना वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कार्यं मे सिद्धिमायानुप्रसन्ने त्वयि दातरि
विघ्नविनाशमायान्तु सर्वाणि सुरनायका विघ्नहर्ता महागणपतये नमः मनसोदीष्टप्रार्थनां समर्पयामि प्रसन्नार्घ्यम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् महागणपतये नमः प्रसन्नार्घ्यम् समर्पयामि प्रसादग्रहणम् ॐ स्वस्ति श्रद्धां मेधां यशःप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे गणनायक प्रसीद प्रसादान् देहि सुप्रसादो अस्तु ॐ महागणपतिप्रसादं शिरसा गृह्णामि आदौ निर्विघ्नता सिद्ध्यर्थं कृत महागणपतिपूजा आराधनेन भगवान् सर्वात्मकः विघ्नहर्ता महागणपतिः प्रीयताम् अथ आसनादिविधिं च करिष्ये घण्टानादः ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजयेदत्र मन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां भ्रमणार्थं रक्षताम् आदौ घण्टानमं दत्त्वा देवताह्वानलाञ्जनम् ॐ जयध्वने मन्त्रमात स्वाहा घण्टास्थदेवताभ्यो नमः सर्वोपचारार्थे पुष्पाक्षतां समर्पयामि भूमिप्रार्थना ॐ स्योना प्रतिविभवानक्षरा निवेशने यच्चाशर्म सप्रथा विष्णुशक्तिसमुत्पन्ने शङ्खवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवि नमोऽस्तु ते भूदेव्यै नमः प्रार्थनां समर्पयामि आसनशुद्धिः ॐ पृथ्वीत्वया धृता लोका देवि त्वं विष्णुना धृता पञ्चधारय मां देवि पवित्रं कुरु चासनम् ॐ विमलासनाय नमः कमलासनाय नमः कुशासनाय नमः मध्ये परमसुखासनाय नमः अनन्तासनाय नमः कूर्मासनाय नमः वराहासनाय नमः पृथिव्यै नमः शिखावन्धनम् ॐ ऊर्ध्वकेशविरूपाक्षे मांसशोणितवक्षिणे तिष्ठदेवि शिखाबन्धे चामुण्डे जपराजिते शिखां बद्ध्वा भैरवप्रार्थना ॐ तीक्ष्णदंस्त्रमहाकाय कल्मान्ते दहनोपमान् भैरवाय नमस्तुभ्यं मनुज्ञां दातुमर्हसि भैरवाय नमः प्रार्थनां समर्पयामि पूजाकलशपूजनम् ॐ कलशं पुष्पगन्धाक्षतैरभ्यर्च्य ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तस्य स्थितो ब्रह्मा मध्ये मातृगणाश्रिता कुक्षौ तु सागरा सर्वे सप्तदीपावसुन्धरा ऋग्वेदोथयजुर्वेदः सामवेदोऽर्वणः अङ्गैश्चैता सर्वे कलशन्तु समाश्रिताः अत्र गायत्री सावित्री शान्तिर्मुष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारकाः सर्वे समुद्रा सरितस्तीर्थादि जलदानदाः
गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशे गंगादि सर्वतीर्थानि आवाहयामि सर्वोपचारार्थे पुष्पाक्षतान् समर्पयामि शङ्खार्चनम् शङ्खं प्रक्षाल्य ॐ इति जलमापूर्य गन्धपुष्पाक्षतैरभ्यर्च्य ॐ पाञ्चजन्याय विद्महे रामगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् शङ्खतीर्थं कलशोदके किञ्चिन्निक्षिप्य पूजोपकरणं सम्प्रोक्ष्य देवस्य मूर्ध्नि त्रिः प्रोक्ष्य आत्मानं च प्रोक्ष्य शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत् पुनः शङ्खे जलं पूरयित्वा गन्धपुष्पैरभ्यर्च्य देवस्य दक्षिणदिग्भागे स्थापयेत् अथ आत्मार्चनं गन्धाधीन्दारयन्हस्ते मूर्ध्निः स्वस्य विनिश्चितेत् अच्युतोऽहमनन्तोऽहं ब्रह्मात्मध्यानपूर्वकम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतिरेणस्य यः परः स महेश्वरः तस्याशिकाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिसेन्द्रस्तोक्षरः परमस्वराः शीर्षस्थपुष्पमवग्राय उत्तरतः चण्डेश्वराय नमः नैर्माल्यं विसृज्य मण्डपं ध्यायेत् उद्यत्पत्रफलाभिनं रविलसद्रम्भाविरालङ्कृतैः तम्बारेकदलैरतालविटपैः सर्वत्र संवेष्टितम् राजच्चामरसम्प्रबद्धमकरोदं च द्विदानान्वितम् युक्तं पुष्पफलैरलङ्कृतमतो ध्यायेन्महामण्डपम् यक्षेभ्यो नमः रक्षेभ्यो नमः अप्सरेभ्यो नमः गन्धर्वेभ्यो नमः किन्नरेभ्यो नमः गोभ्यो नमः मण्डपाश्रितदेवताभ्यो नमः जलगन्धाद्युपचारपूजां समर्पयामि द्वारपालपूजां करिष्ये ॐ धात्रे नमः विधात्रे नमः पूर्वद्वारलक्ष्म्यै नमः ॐ चण्डाय नमः ॐ प्रचण्डाय नमः दक्षिणद्वारलक्ष्म्यै नमः ॐ जयाय नमः विजयाय नमः पश्चिमद्वारलक्ष्म्यै नमः ॐ शङ्खनिधये नमः पद्मनिधये नमः उत्तरद्वारलक्ष्म्यै नमः द्वारपालपूजां समर्पयामि अक्षय्यतृतीया महापूजां कर्तुं महाविष्णोः आवाहनं कर्तुं कलशे वरुण आवाहनं करिष्ये ॐ महीद्योः पृथिवीचन इमै यज्ञं मिमिक्षताम् पिप्रतान्नो हरेमहे ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसे आजिग्रकलशं मह्युर्नारामयस्वत्यात्पा विशन्विन्दव समुद्र इव सिन्धवः साम सहस्र आवय प्रजया पशुभिः सह पुनर्भाविशताद्रिः तन्तं तन्वन्व्रजसो भानुमन्विः ज्योतिष्मरः पथो रक्ष धिया कृतान् अनुल्बणं वयतजो गुवामपो मनुर्भवजनया दैव्यञ्जनम्
इमं मे गंगे यमने सरस्वती शुतुद्रिस्तोमगुंसजता परुष्णिया असेक्निया मरुद्रुदे वितस्तयार्जिकीयेषु नुक्त्या सुशोभया स्योना पृथिविभवा नृक्षरा विवेशनी यक्षानश्चर्म सप्रदा गन्धद्वारान्दराधर्षान् नित्यपुष्टाङ्गीषिणी ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् काण्डात् काण्डात् परोहन्ति परुषः परुषः परे अश्वत्थेव विशदनं पर्णेव वसतिष्कृता गोवाच इन्दिरासतयत् सदवतपूरुषम् या परिनीर्या अफला अपुष्पायाश्च पुष्पिणी बृहस्पतिप्रसूदास्तामुञ्चन्द्रकुम्भरा ॐ बृहस्पते जुषस्वनो हव्यानि विश्वे स्वरत्नानि दाशुषे ॐ तत्त्वाय विब्रह्मणा वन्दमानस्तदाशासेनमानो हविर्भिः हरेणमानो वरुणे हबोध्यरुषं समानायुः प्रमोषी अस्मिन् कलशे वरुणं साङ्गं सायुधं सवाहनं सपरिवारं सजक्तिकम् जलाधिपतिम् आवाहयामि सर्वोपचारार्थे पुष्पाक्षतान् समर्पयामि कलशे महाविष्णोः आवाहनम् ॐ श्रीगुरुभ्यो नमः हरिः ॐ अतो विष्णुर्विचक्रमे त्रेधाविगते पदम् संसमूलस्य वां सुरे त्रीणि पदा विचक्रमे विप्राशोऽभिपन्यवो जागृवांशस्य